मदनातुरचेतसोऽन्वहं भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्ष्यो गिरिजां समार्चिचन् तव नाम कथारताः समं सुदृशप्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति मासमुपाहितव्रताः तरलाक्षीरभिवीक्ष्यता भवान् करुणां मृदुलो नदीतटं समयासीत्तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जलखेलनाकुलः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननास्वथो वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहोः विटपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वसुदृशो यथायथम् इति नर्ममृदुस्मिते त्वयि भ्रुवतिव्यामुमुहे वधूजनैः अयि जीवचिरं किशोरनस्तवद्दासीरव शीकरोषि किं प्रदिशाम्बरमम्बुजे क्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्ष्यताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदामुदा विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं यमुनापुलिने सचन्द्रिकाः क्षणदा इत्यबलास्त्वमूचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयादयि वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिं श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु। सर्वे जना सुखिनो भवन्तु।